वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरो। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अल्पाक्षरम् असन्दिग्धं सारवत् विश्वतोमुखम् अल्पाक्षरमसन्दिग्धं सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। अस्तोभमनवद्यं च सूत्रं सूत्रविदो विदुः उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्रागुः वार्तिकज्ञामनीषिणः तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः प्रत्यया शिवसूत्राणि आदेशा आगमस्तथा प्रत्यया शिवसूत्राणि आदेश आगमास्तथा धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः धातुपाठो गणपातः उपदेशाः प्रकीर्तिताः अथ तृतीयोऽध्यायः द्वितीयः पादः अथ तृतीयोऽध्यायः द्वितीयः पादः षट्सप्तति अधिक एकशततमसूत्रम् 1736 यश्च यणः यश्च यणः भ्राजभासधुर्वि द्युतोर्जीपृजुग्रावस्तु वह्विप् भ्राजभास धुवि धुवि द्युतोर्जीप्रिजु अथवा दुर्वि धुर्वि चिन्तयामि भ्रा दुर्वि धुर्वि सूत्रपठनं भ्राज द्रष्टव्यम्। भ्राजभास धुर्विद्यो द्युतोर्जीपृजुग्रावस्तुवः क्विब अन्येभ्योऽपि दृश्यते अन्येभ्योऽपि दृश्यते भुवः संज्ञान्तरयोः भुवः संज्ञान्तरयोः विप्रसंभ्यो द्वसंज्ञायाम् विप्रसंभ्यो वसंज्ञाय दु डु डु असंज्ञा द्वसंज्ञाया द्वसंज्ञाय द्वसंज्ञाया दह विप्रसंभ्यो कर्मणिष्ठन् दः कर्मणि ठङ् ष्ठन् ठङ् दानीशस युजस्तु तुदसी च मिह पतदश नः खरणे
ताम्भीषसयुयुजस्तु तुदसीसिचस्मिह पतदशनः करणे अलसुखरयोः पुवः हलसुसूकरयोः पुवः अर्तिलूधु सुखन सहचर इत्रः अर्तिलूधुसुखनसहचर इत्रः पुवः संज्ञायाम् उपसंज्ञाय कर्तरि देवतयोः कर्तरी चर्षिदेवतयोः नीतः नीतः मतिबुद्धिपूजार्थेभ्यश्च मतिबुद्धिपूजार्थेभ्यश्च इति पाणिनीयसूत्रपाठे तृतीयाध्यायस्य द्वितीयः पादः इति पाणिनोय पाणिनोय पाणिनीय पाणिनीय इति पाणिनीयसूत्रपाठे तृतीयाध्यायस्य द्वितीयः पादः पाणिनीय गतवर्गे गणः समाप्तः। तुदादिगणे वर्तमानानां विविध धातूनां सार्वधातुक लकार रूपाणि दृष्टवन्तः। भवादिगणः दिवादिगणः तथा तुदादिगणः इति त्रयाणां गणानां धातूनां विस्तारेण दृष्टवन्तः। अद्य चुरादिगणस्य आरम्भं कुर्मः। चुरादिगणः आरब्धः एव गतवर्गे एव। चुरादिगणः किमर्थं चुरादिगणः? तुदादिगणात् अनन्तरं चुरादिगणः पठनीयः अथवा किमर्थं चुरादिगणस्य पठनं कुर्मः? प्रथमगणः, चतुर्थगणः, षष्ठः गणः तथा दशमगणः, एते चत्वारः गणाः तिङन्तानां तिङ्प्रत्ययानां कृते अदन्त अङ्गस्य अन्ते अकारः अदन्त अङ्गं भवति किल 1 4 6 10। अतः अदन्त अङ्गः तिङ्प्रत्ययानां कृते अदन्त अङ्गं तत्तु समानमेव चतुर्षु गणेषु। अतः एतेषां गणानां धातूनां रूपं दृष्ट्वा अनन्तरम् अन्येषां गणानां धातूनां रूपाणि पश्यामः। अत्र इदानीं चुरादिगण चुर् इति धातुः प्रथमधातुः वर्तते अस्मिन् गणे, अतः एव चुरादिगणः। चुरादिः इति बहुव्रीहि समासः। चुर् आदिः यस्य गणस्य सः गणः चुरादिगणः। अतः चुरादयः। चुर स्थेये इति अर्थे प्रयुज्यते। अस्य गणस्य धातोः परः कः प्रत्ययः भवति? तत्कृत्वा एव अनन्तरं तिबादिप्रत्ययः विधीयन्ते। वदतु कः प्रत्ययः भवति? धातोः निच् प्रत्ययः। केन सूत्रेण? चुरादिभ्यः निच्। सत्यापपाशरूपवीणा तूलश्लोकसेना लोभत्वच वर्मवर्णचूर्ण चुरादिभ्यः निच्। तत्र चुरादिभ्यः अस्ति किल। चुरादिभ्यः इत्युक्ते चुरादिगणधातुभ्यः निच् प्रत्ययः भवति। तत्तु सत्यापपाशरूप एते शब्दाः
तेभ्यः अपि निच् प्रत्ययः भवति भवतु। चुरादिगणधातुभ्यः निच् प्रत्ययः भवति एतेन सूत्रेण। 3-1 प्रत्ययः 25तम सूत्रम्। पञ्चविंशति षड्विंशतितम सूत्रम्। 20 सूत्रं किम्? हेतुमति च। हेतुमति च हेतुमति च इत्युक्ते किम्? कौसति हेतुमति च इत्युक्ते हेतुमति च इस् कौसति कॉसेटिव। हेतुमत् यस् स्वतंत्रः कर्ता प्रयोजकः हेतुः इति सूत्रम् अस्ति। स्वतंत्रः कर्ता स्वतन्त्रः यः क्रियां करोति सः कर्ता। कर्ता स्वतंत्रः। अतः एव उक्तं वेदान्ते अपि कर्तुं शक्यम् अकर्तुं शक्यम् अन्यथा वा कर्तुं शक्यं कर्ता किल। स्वतंत्रः कर्ता तत् प्रयोजकः हेतुः। हेतुः इति युक्ते प्रयोजककर्ता इत्यर्थः। हेतुः हेतुमत् यस्य हेतुः अस्ति सः हेतुमत्। हेतुमत् शब्द हेतुमान् हेतुमन्तौ धीमत् शब्दवत् हेतुमन्तः हेतुमति इति सप्तमी। हेतुमति अपि इत्युक्ते प्रेरणार्थे अपि यः प्रेरकः सः हेतुः। प्रेरकः अथवा प्रयोजकः हेतुः। प्रेरके प्रेरणार्थे अपि हेतुमति। हेतुमति च प्रेरणार्थे अपि धातोः निच् प्रत्ययः भवति। केभ्यः धातुभ्यः? सर्वेभ्यः धातुभ्यः। सर्वेभ्यः धातुभ्यः प्रेरणार्थे निच् प्रत्ययः भवति। अत्र हेतुमति च सूत्रम् अस्ति। हेतुः इति एतत् सूत्रं पूर्वम् अस्माभिः दृष्टमेव। हेतुः इत्युक्ते किम्? यः स्वतन्त्रः कर्ता अस्ति तस्य प्रयोजकः हेतुः। तस्य प्रयोजकः हेतुः। तदीयः व्यापारः प्रेषणादिलक्षणः हेतुमान् तस्मिन् अभिधेये धातोः निच् प्रत्ययः भवति इति काशिकायाम् अपि उक्तम्। Operation of the causative agent. When the action of the causative agent to be expressed, then the dhatu will take niche pratyaya. Tadeva hetumati niche. Hetu means the causative agent. Hetuhu. And the operation, action related to the hetu. Causing to direct, causing to do. That is hetumat. Ataha hetumati dhatoho निच् प्रत्ययः भवति। अवगम्यते? अंडरस्टैंड? स्वार्थे चुरादिगण धातुभ्यः निच् प्रत्ययः भवति एव। स्वार्थे भवति। प्रेरणार्थे अपि भवति। स्वार्थे भवतु अथवा प्रेरणार्थे भवतु चुरादिभ्यः धातुभ्यः रूपं तु समानमेव। किन्तु चुरादिगण धातून् वर्जयित्वा अन्येभ्यः धातुभ्यः यदा निच् प्रत्ययः भवति तर्हि कस्मिन् अर्थे भवति? हेतुमति च प्रेरणार्थे एव। भुवादिगण उदाहरणार्थं भुवादिगण धातुभ्यः निच् प्रत्ययः कस्मिन् अर्थे भवति? प्रेरणार्थे किल। प्रेरणार्थे निच् प्रत्ययः भवति। चुरादिगण धातुभ्यः अपि भवति किन्तु तत्र रूपं समानं भवति। अतः सन्दर्भं दृष्ट्वा वाक्यस्य तत्र सन्दर्भं दृष्ट्वा एव वक्तुं शक्यते प्रेरणार्थे निच् प्रयुज्यते अथवा स्वार्थे प्रयुज्यते इति। चुरादिगण धातूनां कृते सन्दर्भं दृष्ट्वा एव वक्तुं शक्यते प्रेरणार्थे निच् प्रयुज्यते वा अथवा स्वार्थे वा प्रेरणार्थे वा इति। अन्येभ्यः धातुभ्यः निच् प्रत्ययः प्रेरणार्थे एव भवति किल। अतः सत्य भवतु निच् प्रत्ययम् इदानीं योजयित्वा धातोः
किं सिद्ध्यति? प्रत्यय न न न, निच् प्रत्ययं योजयित्वा धातोः किं भवति? नव धातु नूतन धातुः। केन सूत्रेण? सनाद्यन्ता धातवः सनाद्यन्ताः धातवः सूत्रेण नूतन धातुः। सनादि इत्युक्ते तत्र 12 प्रत्ययाः सन्ति। तेषु निच् अपि एकः प्रत्ययः सनादि प्रत्ययः। अतः सनाद्यन्ताः धातवः। कीदृशः धातवः? औपदेशिकधातवः वा? धातुपाठे अस्ति वा? आतिदेशिक आतिदेशिक धातुपाठे न सन्ति, जरैवड् धातु। अतः आतिदेशिकधातवः। आतिदेशिकधातवः कस्मिन् गणे वर्तन्ते? वादिगण वादिगणे। वादिगणे वादिगणाः ते इति मन्तव्यः। अतः एव यदा तुप् प्रत्ययः परः भवति शप् भवति। शप् तु उत्सर्ग उत्सर्गसूत्रं। कर्तरि सार्वधातुके शप् इति न तु केवलं भुवादिगणधातूनां कृते, तत्तु उत्सर्गसूत्रं। सार्वधातुके प्रत्ययपरे धातोः शप् भवति इति उत्सर्ग नियमः सूत्रमस्ति किल। यदि धातुः द्विवादिगणः भवति तर्हि द्विवादिभ्यः शन्, तत्र अपवादेन शन्। तुदादिगणः चेत् तुदादिभ्यः शः अपवादेन। स्वादिगणधातुः चेत् स्वादिभ्यः श्नु इति एतानि सूत्राणि अपवादसूत्राणि। किन्तु उत्सर्गः कर्तरि सार्वधातुके धातोः शप् एव भवति। अतः अत्रापि सनाद्यन्ताः धातवः आतिदेशिकधातुभ्यः अपि तिङ् प्रत्यये परे शप् एव भवति किल। शप् कृत्वा अनन्तरं वयं जानीमः अङ्गकार्यं भवति। अङ्गकार्यं कृत्वा रूपसिद्धिः भवति इदानीम् अत्र। अतः एतानि सूत्राणि ज्ञातव्यः। सत्यापपाशरूपवीणातूलश्लोकसेन लोमत्पशवर्णवर्णचूर्णचुरादिभ्यः निच् इति सूत्रेण चुरादिगण धातुभ्यः निच् प्रत्ययः भवति। निच् प्रत्ययं योजयित्वा अत्र एतत् स्मर्तव्यं, ज्ञातव्यं। तत्र किञ्चित् अङ्गकार्यं भवति। किं तत्? अचोन्निति इति पूर्वं दृष्टम्, अतोपदयः अपि दृष्टम्। किं भवति एतेन सूत्रेण? 7384 अपि अस्ति सार्वधातुकार्धधातुकयोः। पुगन्त लघुपदस्य 7384 अपि अस्ति। एतानि गुणवृद्धि अङ्गकार्याणि सूत्राणि किल। निच् प्रत्ययः तत्र चकारः इत् वर्णः हलन्त्यम् इति सूत्रेण इत्। मूर्धन्य नकारः मूर्धन्यनकार निच् प्रत्यये नकारः अस्ति किल। चकारः हलन्त्यम् इत्। नकारः नकारः इत्वा न इत्वा इत्वा न वा वदतु। इत्येव। केन सूत्रेण इत्संज्ञा दीयते? चुटु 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 इति प्रत्ययस्य आदिः चुटु। टवर्ग वर्णः नकारः चुटु इति सूत्रेण तस्यापि इत्संज्ञा, तस्य लोपः। लोपं कृत्वा कः अवशिष्टः भवति? इ एव, इकारः एव किल। किन्तु यद्यपि चकारेण किमपि अङ्गकार्यम् अथवा विशिष्ट अङ्गकार्यं वा किञ्चित् न भवति, विशिष्ट अङ्गकार्यं, तथापि नित्वात् कीदृशः प्रत्ययः? नित् प्रत्ययः। नित्वात् अचोन्निति इति युक्ते तत्र निति प्रत्यये परे
अचः अजन्त अङ्गस्य किं भवति? अजन्त अङ्गस्य अन्तिमवर्णस्य स्थाने वृद्धिः आदेशः भवति। आम्। अन्ते अकारः तत्तु न भवति। केचित् धातवः सन्ति अस्मिन् गणे एव, किन्तु तस्य अन्य अङ्गकार्यं भवति, तेन अकारस्य लोपः भवति। अतः अकारस्य अकारः न भवति। भवतु आकारः, यदि आकारः भवति तत्र पुक् आगमः अथवा कश्चित् आगमः भवति, अतः तदपि तत्र अन्ते न भवति। अन्ते अतः कः भवति? यदि एजन्तः चेत् एजन्तधातूनां किं भवति? नित् प्रत्यये परे एजन्तधातूनां वदतु। तिङन्तधातूनां मीनिङ्ग् अत्र पश्यतु, अजन्त अङ्गस्य अजन्तस्य अङ्गस्य निति प्रत्यये परे तत्र वृद्धि अङ्गकार्यं भवति। अचः अच् इत्युक्ते अवर्णः इत्युक्ते अकारः आकारः, अनन्तरम् इक् प्लस् एच्। अवर्णान्त विषये दृष्टवन्तः। तत्र अवर्णान्त धातुः अकारस्य लोपः भवति अथवा आकारस्य पुक्कः भवति, अतः अन्ते अकारः अवर्णः न दृश्यते। भवतु इक् वर्णः। यदि एच् वर्णः अस्ति तर्हि किं भवति? निच् प्रत्यये परे उपदेशे आदेशः अशीति किल? एजन्त धातूनाम् आकार आदेशः भवति अशीति प्रत्यये परे। यथा अस्माभिः कुत्रचित् दृष्टम्। उदाहरणार्थं द्यै धातुः अस्ति किल? द्यै प्लस् ल्युट्, उदाहरणार्थं ल्युट् प्रत्यय। परः किमस्ति? न षित् प्रत्ययः। अतः अन्ते धातोः अन्ते एच् वर्णः अस्ति, ऐ। अतः एजन्तधातूनाम् आकारादेशः भवति। या अत्र ल्यु इत्युक्ते यु तत्र अण आदेशः, तेन ध्यान इति रूपं किल? ध्यानम्। अतः यदि धातुः एच् धातोः अन्ते एच् वर्णः अस्ति, तत्र आकारादेशः भवति। उपदेशे आदेश उपदेश अशीति। अतः एज् अपि आकारान्त धातुः भवति। तदनन्तरं कश्चित् आगमः भवति। भवतु अतः अन्ते इक् वर्णः अस्ति चेतेव वृद्धिकार्यं भवति। इक् वर्णः इत्युक्ते के वर्णाः इक् प्रत्याहारे अन्तर्भवन्ति? इकारः इ अथवा उ किल? लकारः तो न दृश्यते धातु। लकारः निच् प्रत्यये परे किं भवति? विवर्णान्तस्य ऐ वृद्धिकार्यं भवति। विवर्णस्य ऐ भवति। अत्र औ, अत्र तदेव उक्तम्। अचोन्निति सूत्रेण वृद्धिकार्यं भवति। निति प्रत्यये निति प्रत्यये निच् प्रत्ययः नित् प्रत्ययः। अतः नित् प्रत्यये परे इकः अङ्गस्य वृद्धिः भवति। भवतु यदि उपधावर्णः ह्रस्वकारः तर्हि किं भवति? तस्य वृद्धिः, तस्यापि वृद्धिः भवति। उपधावर्णः ह्रस्वकारः, उदाहरणार्थं पश्यतु, पट् धातुः अस्ति। पट् प्लस् निच् उपधा वर्णः अकारः। अकारस्य वृद्धिवर्णः पाकारः, पाट् पाटी किल? इकः इगन्तस्य वृद्धिः
अतः उपधायाः वृद्धिः। यदि उपधावर्णः इदानीं पश्यतु, यदि उपधावर्णः ह्रस्व इक् तर्हि किं भवति? ह्रस्व इक् वर्णः तत्र सार्वधातुक आर्धधातुकयोः पुगन्तलघुपदस्य अस्ति किल, लघु उपदस्य सार्वधातुक आर्धधातुकयोः नित्प्रत्ययः आर्धधातुकप्रत्ययः। अतः ह्रस्व इकः स्थाने कस्य आदेशः? गुणादेशः भवति किल। 7386 पुगन्त लघुपदस्य तदपि दृष्टं पूर्वं 7384 7386। अतः एतानि त्रीणि अङ्गकार्याणि सम्भवन्ति। पश्यतु, यदि अङ्गस्य अन्ते इक् वर्णः अस्ति तर्हि किं भवति? इगन्तस्य वृद्धिः, ह्रस्व अकारस्य वृद्धिः, अथवा ह्रस्व इक् ह्रस्व इकः उपधायिक ह्रस्व उपधायिकः गुणः इति एतेषु एकं कार्यं नित् प्रत्यये परे भवति। यदि धातुः इगन्तः भवतु अथवा धातोः उपधावर्णः ह्रस्वाकारः अथवा उपधावर्णः इक् वर्णः ह्रस्व इक् वर्णः तर्हि वदतु। अतः उपधायाः वृद्धिः ह्रस्व इक् उपधायाः ह्रस्व इक् ह्रस्व अकारस्य ह्रस्व अकारस्य ह्रस्व अकार उपादास्य ह्रस्व उपधाकारस्य ओके ह्रस्व उपधाकारस्य वृद्धिः। क्षम्यताम्, यस्। इगन्तस्य नित् प्रत्यये परे एतानि अङ्गकार्याणि सम्भवन्ति। इगन्तस्य वृद्धिः अथवा ह्रस्व इक् उपधाकारस्य वृद्धिः अथवा ह्रस्व उपधायिकः गुणः अगम्यते। एतत् केन सूत्रेण इगन्तस्य वृद्धिः? 72115 अचोन् इति। ह्रस्व उपधाकारस्य वृद्धिः अतोपधायाः। ह्रस्व उपधायिकः गुणः पुगन्तलघुपदस्य 7386। Understand? Vachaspati. Yes. Is it clear? त्रीणि अङ्गकार्याणि। Okay. Okay. Clear? Okay. Yes. Okay. Okay. नूतनधातुः इदानीं नूतनधातुः सिद्ध्यति निष्प्रत्ययं योजयित्वा। अत्र वदतु, सः धातुः परस्मैपदी भवति वा आत्मनेपदी भवति? परस्मैपदी परस्मैपदी भवति अथवा आत्मनेपदी भवति? आदिदेशिकधातुः यः धातुः नूतनधातुः निजन्तधातुः निष्पत्तिं योजयित्वा निष्पद्यते तस्य अथवा तेभ्यः परस्मैपदप्रत्ययाः विधीयन्ते वा आत्मनेपदप्रत्ययाः? वदतु सर। उभयपदी इत्युक्ते कर्तृगामी क्रियापले आत्मनेपदी पदप्रत्ययः, धातुः आत्मनेपदी इति मत्वा आत्मनेपदप्रत्ययः, परगामी क्रियापले इति मत्वा धातुः परस्मैपदी इति मत्वा परस्मैपदप्रत्ययः भवति। अतः उभयपदी निचश्च किल। यदि कर्ता क्रियां करोति, क्रियायाः प्रयोजनं, क्रियां किमर्थं करोति? स्वस्य कृते एव। क्रियायाः फलं कर्ता एव अनुभवति चेत् तर्हि आत्मनेपद प्रत्ययाः भवन्ति।
परार्थम यदि क्रियां करोति तर्हि परस्मैपद प्रत्ययः अवगम्यते आत्मनः कृते वा परार्थः परस्य कृते वा आत्मनः कृते यदि क्रियां करोति तर्हि आत्मनेपद प्रत्ययः परस्य कृते कर्म करोति चेत् परस्मैपद प्रत्ययः भवति धातोः अतः एव उभयपदी अवगम्यते वा अंडरस्टैंड और डिफिकल्ट टू फॉलो इन संस्कृतम It's difficult, but it's possible. oh you tell me difficult means I will tell in English also right both see रामः पचति पच धातु उभयपदी दुपचश पचति then why don't you say pachate pachati tells something Rama cooks not only for himself Rama cooks for others that meaning is implied parasmaipadi pararte pararte parasya arte pararte parasya for others he cooks he does action does for the sake of others if he cooks only for himself in a small glass tumbler rice only for himself not for others not even for his wife then it is atmanepadi pachate ramah pachate understand so kartragamini kriyapale paragamini kriyapale that kriyapala is for karta it's the kriyapalam is intended by the karta for himself then the dhatu will be considered as atmanepadi therefore atmanepada pratyaya bhavati if the paragamini kriyapale kriyayah palam the result of kriya it is intended for others then paras dhatu will be considered to be parasmipadi and parasmipada pratyaya will come therefore only we say nijanta dhatus are ubhayapadi you understand Understand. This nischa nichascha sorry, nichascha then is for causative and also churadi, both we can consider ubhayapadi. Everything nish with the nijanta. चुरादि गण तत्र धातोः स्वरः द्रष्टव्यः yes निचश्च yes for both we can say किन्तु तत्र चुरादिगणे केचित् धातवः परस्मैपदी परस्मै भाषाः केचित् आत्मनेपद भाषाः अस्ति सन्ति पश्यतु ओके ओके अत्र अत्र न उक्तं परस्मैपद किन्तु केचित् धातवः परस्मैपदिनः केचित् धातवः आत्मनेपद तद्विषये वयं पश्यामः विस्तारेण विल सी इन डिटेल लेटर ओके डोंट वरी अबाउट इट नाउ तत्र केचित् केचन धातवः परस्मैपदिनः कथं परस्मैपदिनः कथम् आत्मनेपदिनः इति वयं पश्यामः ओके understand that we are going to see that in detail later okay then एतमति च तदपि दृष्टं प्रेरणार्थे निच् अतः सत्याप एतत् स्पाशरूपवीण इति सूत्रेण निच् स्वार्थे निच् चुरादिगण धातुभ्यः स्वार्थे निच् भवति प्रेरणार्थे एतमति च इति सूत्रेण निजन्तं after niche adding niche we get a new dhatu by the sutra sanadyantaः धातवः आतिदेशिक धातवः कर्तरि सार्वधातुके शब् भवति 368 okay by default these dhatus are considered to be ubhayapadi by default then there are specific order that we will see Churadi this is what I said iganta will take vriddhi Asvaika pada will take guna
Rasvatu pada will take vriddhi. Right? Yes. Understand? Understand. Okay. Idanim bhavatu atra pashyatu चुरादिगण धातवः नित्य निजन्ताः चुरादि इत्युक्ते किम् अत्र पश्यतु एते धातवः नित्यं नित्यनिजन्तः इत्युक्ते निच् प्रत्ययः अवश्यं भवति एव अत्र पश्यतु राम यद्यपि धातुपाठे परस्मैपदभाषाः आत्मनेपदभाषाः इति न उक्ताः तथापि अस्मिन् गणे चुरादिगणे केचित् धातवः विकल्पेन केचित् धातुभ्यः केभ्यः धातुभ्यः विकल्पेन निच् प्रत्ययः भवति अतः नित्यनिजन्ताः सन्ति वैकल्पिकनिजन्ताः अपि सन्ति वयं सर्वान् विस्तारेण पश्यामः ओके वन बाय वन स्लोली इदानीं नित्यनिजन्ताः तत् इत्युक्ते एतेभ्यः ये धातवः सन्ति तत्तेभ्यः निच् प्रत्ययः अवश्यं भवति एव नित्यनिजन्ताः एव अतः निचश्च इति सूत्रेण एते धातवः उभयपदी भवति अंडरस्टैंड that dhatu which will take mandatorily niche will be उभयपदी कर्तव्यप्राय क्रियापले आत्मनेपदी परगामी क्रियापले परस्मैपदी अवगम्यते यस वचस्पति अत्र पश्यतु नित्य निजन्त चुरादिगण धातुषु अजन्त धातवः इत्युक्ते अन्ते अच् वर्णः उदाहरणार्थं ज्ञा धातुः अस्ति नियोगे ज्ञा इति धातुः कुत्र वर्तते ज्ञा धातुः नवमगणे अपि वर्तते तत्र ज्ञाने इति अर्थे ज्ञा धातुः वर्तते किन्तु अत्र नियोगे नी पूर्वक योगे नियोगे इति अर्थे नियोगे इत्युक्ते किम् आज्ञा आर्डर तदेव नियोगः ओके नियोगे अर्थे तत्र इदानीं वदतु ज्ञा प्लस निच् ज्ञा प्लस निच् कृत्वा किं भवति रूपं ज्ञा प्लस निच् अन्ते किम् अस्ति मया पूर्वम् उक्तम् यदि अन्त्यवर्णः अकारः अस्ति तर्हि तस्य अकारस्य केनचित् सूत्रेण लोपः भवति यदि आकारः भवति तत्र कश्चित् आगमः भवति मया उक्तं किल सम् आगमा विल् कम् फॉर आकारान्त धातु नित् प्रत्यये परे नौ परे when ni follows some agama will come agama is in this case puk agama kitvat ante bhavati we will see that sutram don't worry just see this nya plus nich nya puk plus nich atah nya plus e tena sanadyantah dhatu sutreణ జ్ఞాపి इति नूतन धातुः सिद्ध्यति इदानीं ज्ञापि इति धातोः लट् रूपं वदतु ज्ञापि प्लस तिप् कर्तरि सार्वधातुके शप् ज्ञापि प्लस शप् प्लस तिप् ज्ञापि शप् कृते अंगं भवति ज्ञापि प्लस शप् तिङ् कृते तिङ् कृते अंगं भवति ज्ञापि प्लस शप् अत्र ज्ञापे अंगकार्यं कृत्वा ज्ञापे प्लस अ ज्ञापय प्लस टी ज्ञापयति विज्ञापयति आज्ञापयति निचश्च इति सूत्रेण ज्ञापयति अथवा ज्ञापयति उभयपदी In the first row of the table is missing the three, the last column. Which one missing? Last column of first row. Last
ज्ञापाय टी मिसिंग ओके ज्ञापयति इदानीम् अत्र पुक् आगमः कथं भवति इति पृच्छेत् तदर्थमेव एतत् सूत्रम् अस्ति पश्यतु 7336 अर्ति ह्री ली री क्नोयि क्ष्मायि अन्ते किम् अस्ति क्ष्मायि इति धातुः अन्ते किम् अस्ति आताम् आताम् इत्युक्ते आकारान्त धातूनां पुङ्नौ इत्युक्ते पुग्नौ इत्युक्ते किम् सन्धिविच्छेदं कृत्वा पुक् नौ नौ इत्युक्ते नौ नी नी इति प्रातिपदिकं तस्य सप्तमी विभक्ति नौ नी परे इत्युक्ते प्रत्यये नकारः मूर्धनि नकारः इत्वर्णः नौ परे निच् प्रत्यये नी परे निच् वा निङ् वा कोऽपि भवतु नौ परे पुक् आगमः भवति पुक् प्लस् नौ सन्धिं कृत्वा ककारस्य किं भवति यरः अनुनासिके अनुनासिको वा तेन पुङ् पुङ्नौ तदेव सूत्रम् एतत् सूत्रं पुनः विस्तारेण पश्यामः अत्र एतदेव आवश्यकम् आकारान्त धातूनां नौ परे पुक् आगमः भवति अतः अत्र निश् प्रत्ययः नौ परे निश् प्रत्ययः परः अस्ति आकारान्त धातूनां धातुभ्यः धातोः परः अतः पुक् आगमः भवति तेन ज्ञापि इति रूपं ज्ञापयति इति सार्वधातुक लट्लकार रूपं प्रथमपुरुष एकवचनं ज्ञापयति अथवा ज्ञापयते अवगम्यते अंडर्स्टैंड Yes. आकारान्त ज्ञाधातोः रूपं ज्ञापयति अथवा ज्ञापयते इदानीं राम लङ् रूपं वदतु आत्मनेपदी आत्मनेपदी हम्म ज्ञापते ज्ञापेते सर ज्ञापन्ते व्हाट सर लङ् oh lang sorry अज्ञापयत अज्ञापयत अज्ञापता अज्ञापयताम् अज्ञापय अज्ञा अज्ञापयत अज्ञापयेताम् अज्ञापयत अज्ञापयेताम् अज्ञापयन्त अज्ञापयथाः अज्ञापयेताम् अज्ञापयध्वम् अज्ञापये अज्ञापय अज्ञापयावहि अज्ञापयामहि राम लिंग रूपम परस्मैपदी me again no sorry वाचस्पति बता लिंग ज्ञापयेत् ज्ञापयेताम् ज्ञापयेयुः ज्ञापयेः ज्ञापयेतम् ज्ञापयेत ज्ञापयेयम् ज्ञापयेव ज्ञापयेम परस्मैपद रूपं सुलभमेव इदानीं ज्ञाधातोः ज्ञाधातुः नित्य निजन्त धातुः अतः निष्प्रत्ययः अवश्यं भवति अनन्तरं पुक् आगमं कृत्वा तस्य रूपं ज्ञापयति अथवा ज्ञापयते किल भवतु अनन्तरं कः अस्ति कः धातुः स्यु स्यु इति धातुः चुरादिगणे सहने अर्थे अथवा असने सहने अर्थे स्यु धातुः अस्ति एतदपि उभयपदी एव निचश्च इति सूत्रेण परगामी क्रियापरे स्यु भवतु स्यु धातोः रूपं स्यु धातुः चुरादिभ्यः च्यु च्यु प्लस निच् वदतु किं भवति च्यु प्लस निच् chu plus h chu plus e and
Chew is एंडिंग में उकार निच् प्रत्यये परे yes. उकारस्य किं भवति अन्तिमवर्णस्य उकारस्य सार्वधातुकारधातुकयोः इगन्तस्य वृद्धिः not सार्वधातुकार्धधातुकयोः अचोन् इति 72115 that's what we saw I showed you in the beginning itself 7 सार्वधातुकार्ध इगन्त will take what not सार्वधातुकार्धधातुकयोः therefore chew will become Chow. Chow plus e idanim what Sandhi come on yeah you should not think too much huh This chai plus e chai how will right sorry it is yeah chai or chai v chavi samita chavi chavi iti nutana dhatuh chavi plus tip chavi plus tip what rupam chave cha vayati chavet katam bhavati vi ve antaram vai syavayati अथवा syavayate right syavayate yes तद्वत् भू धातु भू इति धातुः अस्मिन् गणे अपि वर्तते कुत्र अस्मिन् गणे इत्युक्ते भुवादि चुरादिगणे भू धातुः भुवादिगणे अपि अस्ति भूसत्तायाम् अत्र भुवः तत्र भू प्राप्तौ अर्थे अपि चुरादिगणे वर्तते तत्र चुरादिगणे उभयपदी भू अवकल्कने चिन्तने इति अर्थे भू धातुः भू प्लस निच् रूपं वदतु भू प्लस निच् अजन्त धातुः भू भौ वृद्धि कार्यं भवति 72115 भौ प्लस ई भावी भाव प्लस ई भावी प्लस तिप भावयति धृ धातुः धृ प्लस निच् मचस्पति वदतु धृ प्लस निच् धार yes वृद्धि so dhru will become dhar then dari plus tip will become धारयति इति एते चत्वारः धातवः अस्मिन् गणे वर्तते नित्य निजन्त चुरादयः तत्र प्रथम धातुः एव आकारान्त धातुः तस्य पुक्कमः भवति अन्ये ये धातवः वर्तन्ते अन्ये धातवः ते तु उकारान्त ऋकारान्त उकारान्त धातुः तेभ्यः निष्पत्तिं योजयित्वा अङ्गकार्यं कृत्वा रूपं भवतु इदानीम् अनन्तरम् अत् उपदा धातुः उपदावर्णः अकारः रक इति धातुः वर्तते रक् इति धातुः अनुबन्धस्य लोपं कृत्वा रक् आस्वादने रक् प्लस निच् रामा राक् प्लस निच् राकी राकी प्लस श प्लस तिप राकयति राकी राके राकै राकयति अथवा राकयते वाचस्पति लग् धातुः आस्वादने उपदावर्णः अकारः कस्य सूत्रस्य प्रसक्तिः भवति उपदावर्णस्य वृद्धिः केन सूत्रेण अतोपदायाः वृद्धिः 72116 इदानीं वदतु रूपं किम् लागयति लागय अथवा लागयति उभयपदी
लाघयति अथवा ओ लाघयते। राम गज शब्दे गा गाजय गाजयति राजयति अथवा ते। बज वाचस्पति भाजयति भाजयते। राम व्रज व्रा व्राजय व्राजयति व्राजयते। उपधावृद्धि की केन सूत्रेण? अतः उपदाय। राम One thing, this repa is यस घट घट अथवा घट एव। राम yes. सॉरी Ga वाचस्पति वाचस्पति क्षम्यताम्। घाटाय घाटय घाट घाटयति घाटयति। घाटयते। चट राम चाटयति चाटयते। नट अवस्यन्दने नाटयति नाटयति। शट राम शाठय शाठयति शाठयते। श्वठ स्वाठयति स्वाठयते। श्वाठ। This shut, I think some not same style. What? Shata shataya. Okay. Rama khada Khadayat khadayat खादयति अथवा khadaya khadayati khadayate। खादयति खादयति इति अत्र बहवः धातवः सन्ति। प्रत्येकं वर्गे रूपाणि पश्यामः। भवतु एते सर्वे कति धातवः सन्ति? 31 धातवः एते अत अत् उपधा धातवः इत्युक्ते उपधा वर्णः अकारः तस्य अतोपधायाः वृद्धिः सूत्रेण दीर्घत्वं भवति किल? प्रथमं किं दृष्टवन्तः? अजन्तधातवः 4 धातवः। अनन्तरम् एते 30 धातवः सन्ति। अनन्तरम् एतत् पश्यतु ञपादयः मितः। अत्र कृपया धातुपाठं पश्यतु। ञपादयः कुत्र अस्ति? ञपादयः ञप् धातुः कुत्र अस्ति इति द्रष्टव्यम्। अत्र ञपादयः ञप् धातुः कुत्र अस्ति? कथं द्रष्टव्यं ञप् धातुः कुत्र अस्ति इति? वदतु। इंडेक्स इंडेक्स द्रष्टुं शक्यते। तत्र ञप् अस्ति किल? अत्र पश्यतु 76 षट्सप्ततितम धातुः ञप् ञपामिच्छ अस्ति वा? दृश्यते? आम् ञप वा न वा? ञपमिच्छ।
ञप दृश्यते किल, ञप मिच्छ 76, यम च परिवेशने, चः परिकल्पने, रः त्यागे च, बल प्राणने, चिंचयने, नान्ये मितो मितः अहेतौ इति गणसूत्रम्। दृश्यते किम्? 200तम तद् वाक्यमस्ति किल, 82, नान्ये मितः अहेतौ, हेतौ। न अन्ये मितः अहेतौ। अत्र एतत् द्रष्टव्यम्। ञप् धातुः अस्ति, ञप् धातोः आरभ्य, कृपया शृणोतु सावधानेन, ञप् धातोः आरभ्य चिङ्चयने इति धातु पर्यन्तं कति धातवः सन्ति? 1 2 3 4 5 6 षड्, षष्टि षड् षट् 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 इति षड् धातवः सन्ति। तेभ्यः एते धातवः मित्, एतेषां धातूनां मित् संज्ञा अस्ति। एतेषां ओ धातूनां मित् संज्ञा अस्ति। अतः एतेषां धातूनां मित् संज्ञा अस्ति। निच् प्रत्यये परे किं भवति? अत्र फुट्नोट् पश्यतु। फुट्नोट् कुत्र अस्ति? ञप् 76 अस्ति। क्षीरस्वामी मारणतोष निशामनिषि इत्यादिकं पठति, पठतु। चः एकनिमिषम्। अत्र 76 ओके। ओके, अत्र पश्यतु 82 ञपादि व्यतिरिक्ता धातवः अहेतुमन्नौ मितः न भवन्ति इत्यर्थः। 82 गणसूत्रमस्ति, न अन्ये मितः हयेतौ इत्युक्ते एते षड् धातवः सन्ति किल, ञपः आरभ्य चिङ्चयने पर्यन्तम् एते षड् धातवः षड्नां धातूनां मित् संज्ञा अस्ति। अतः निच् प्रत्यये परे एतेषां धातूनां पुनः रस्वः भवति। मितां रस्वः इति सूत्रम् अस्ति। मितां रस्वः इति धातुपाठे सूत्रम् अस्ति, तत्र द्रष्टव्यं कुत्र अस्ति मितां रस्वः। मितां रस्वः इति सूत्रम् अस्ति। एकनिमिषं, कुत्र चिन्तयामि? षष्ठाध्याये 6492 कृपया पश्यतु। मितां रस्वः अस्ति वा? 64, please see. We will see all this with the sutra elaborately later. Just understand that much is enough now. 6492. मितां रस्वः दृश्यते वा? Oh, 64, okay. अत्र दृश्यते वा मितां रस्वः? स्क्रीन् पश्यतु, रैट् सैड्। किम् उक्तं? मितां रस्वः। मिताम् इत्युक्ते मित्। रस्वः मित् एते षण्णां धातूनां मित् संज्ञा अस्ति। अतः नौ परे उपदा वृद्धिः भवति किल, उपदा वृद्धिः भवति किल, वृद्धिं कृत्वा पुनः एतेन सूत्रेण रस्वादेशः करणीयः, तदेव अर्थः। पश्यतु, अत्र ञप् धातुः अस्ति, ञप् धातुः अस्ति, ञप् प्लस् निच्
ञ प्लस निच् किं भवति? उपधावर्णः अकारः, ह्रस्व अकारः, अतः उपधायाः वृद्धिः भवति, वृद्धि ञ प्लस निच्। किन्तु ञप् धातोः का संज्ञा अस्ति? मित् संज्ञा अस्ति। अतः मितां ह्रस्वः इति सूत्रेण निच् प्रत्यय परे यः वृद्धिः अभवत् तस्य पुनः ह्रस्वादेशः भवति, ञप् भवति। अतः ञप् प्लस निच् ञपि एव नूतन धातुः, सनाद्यन्तः धातुः। तेन किं भवति? ञप् ञपि प्लस टिप्, तत्र शप् आदेश, शप् घनविकरणं कृत्वा शपि प्लस ञपि प्लस शप् ञपे ञपै ज्ञापयति, ज्ञापयति इति रूपम्, ज्ञापयति। तदेव अत्र उक्तं ञप् मितां ह्रस्वः ज्ञपादयः मितः। एते षड् धातवः ज्ञपादयः, तेषां मितां ह्रस्वः इति सूत्रेण ह्रस्वादेशः भवति। अतः ज्ञपय ज्ञपयति ज्ञपय ज्ञपय ज्ञपयति ज्ञपयते। राम वदतु, यं धातोः रूपं किम्? तद्वत् यमयति यमयति यमयते यमयते। राम वाचस्पति चः परिकल्पने चहयति चहयते। चहय। अत्र एतेषां धातूनां कृते एव मितां ह्रस्वः भवति, अन्येषां धातूनां न, एतत् स्मर्तव्यम्। रख् राम राहयति राहयते रहयति रहयते। वाचस्पति बल बलयति बलयते। एकः धातुः अस्ति, कः चि, चिङ् धातु चयने तदपि अस्ति, चि चिङ् चयने। राम रूपं किम्? चि चिं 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 चिंयाय चिंयाय चि निच् प्रत्ययं कृत्वा इगन्तस्य अचोनिति सूत्रेण वृद्धि आदेशः भवति किल? छै। अतः एषः धातुः चै भवति किल? चै धातु चै भवति, किन्तु अस्य मितां चै अनन्तरं किं भवति? चै प्लस निच्, चै प्लस निच् चाय, किन्तु मितां ह्रस्वः सूत्रेण ह्रस्वादेशं कृत्वा चै प्लस निच् चै, अनन्तरं शप् प्लस टिप् चै चये चयै चाययति इति रूपम्। अवगम्यते? चययति अथवा चययते। अंडरस्टैंड वाचस्पति? ची धातु, yes. This mitam hraswah would not prevent of doing chai in the first place. Why? Because E is already hraswa. So then so it will prevent. Not like that. अंगकार्यं भवति एव। 6492 अस्ति, अचोङ्गिति तु 72115. ओके, सो अंगकार्यं कृत्वा
पुनः ह्रस्व आदेशं करणीयम्, ह्रस्वादेशः करणीयः, तेन एव चययति इति रूपम्. Only for this 6 dhatus this rule will apply. Mitam rasvaha. Mitam rasvaha iti sutram. Nyapadeha mitaha iti tatra na अन्ये mitaha ahetau. Gana api asti. Tena etesham shannam dhatunam eva vriddhi. See, why rasvaha should say it has to become, it would have become vriddhi, then only rasva desha is done. Rasva already is done, therefore vriddhi should not do, then no logic. Vriddhi is done, and after that you make it rasva. That is why mitam rasva. Otherwise, why mitam rasvaha? You should say that. Okay. Mitam rasva doesn't prevent vriddhi karya. Vriddhi you do it, but after this 6 dhatus are mit dhatus. Therefore, you apply the sutra mitam rasvaha and make the dhatu arasva. Make the dhatu rasva means whatever the vowel in the dhatu, that you make it rasva. If it is vriddhi, you make it rasva. Therefore, chayayati iti rupam. Understand? Yes. And 82, the Ganesh Sutra, nanye mitaha ahetau. The sutra says, nyapadi vatirikta dhatu, other than these 6 dhatus, ahetumat. Ahetumat means, what is ahetumat? What is ahetumat? Not There causative. are two meanings which is added, I said. Swarte and hetumati, preranarte. Ahetumat, if nich is added in the sense of not hetu, ahetumat, then now pare, that is now ahetumat now, then mitaha na bhavanti. It will not be mitaha. That is this nyapadi vitiriktaha dhatavaha ahetumat ahetumannau mitaha na bhavanti ityartaha. That is, Churadigana dhatus will take nich, swarte nich, and prayojaka, that is preranarte api nich. Preranarte nich by the sutra hetumati. So, for those dhatus which take swarte nich, those dhatus which take nich prataya swarte, among those dhatus, this 6 dhatus starting from shap up to ching, this dhatu only mita dhatu. With these dhatus when take nich, then upada will become rasva, not for the other dhatus. That is the meaning of this vakya. More we will see in the next class. Think about that. We will see. I have to go now. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavasishyate. Om Shanti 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 Harihi Om Shri Guru Bhyo Namaha. Harihi Om Dhanyavadaha. Dhanyavada. Thank you. Thank you.